Jai Gurudev children, Jai Gurudev to all. In the last video, we have studied 23rd and 24th shloka from Bhaja Govinda. Today's video, we are going to study the next two, that is 25th and 26th shloka. So, I will teach you. Please chant along with me. शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानम् सर्वत्रोऽसृज भेदाज्ञानम्. I repeat. शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानम् सर्वत्रोत्सृज भेदाज्ञानम्. भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति दुकृञ्जकरणे. भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते. Let us study the 26th shloka. कामं क्रोधं लोभं मोहम् त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञान विहीना मूढा ते पच्यन्ते नरकनिगूढा. I repeat. कामं क्रोधं लोभं मोहम् त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञान विहीना मूढाः ते पच्यन्ते नरकनिगूढाः. भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति दुकृञ्जकरणे नहि नहि रक्षति दुकृञ्जकरणे. भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते. Practice well, children. All the shlokas from Bhaja Govindam. Have a good day. We will meet in the next video with different shlokas. Jai Gurudev. Have a good day.